ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच संतता कृपया विष्णुम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनायजष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैव्यम् आत्मगमपार्थ नैतत्त्वयुपपद्यते शुद्धम् हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथम् भीष्महम् सङ्ख्ये द्रोणम् च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन। गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुम् वैक्षमपीह लोके। हत्वार्थकामान्स्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रदीक्षान्। न चैतद्विदमः कतरन्नु गरीयः यद्वा जयेमा यदि वा नो जयेयुः। याने महत्वा न जिजीविषामः ते अवस्थिता प्रमुखे दातराशाः। कार्पण्यदोषोपहतः स्वभावः उच्चामि त्वां धर्मसम्मूढचेता। श्रेयस्या निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादि मां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यज्जोकमुच्चोषणमिन्द्रियाणाम्। आवाप्य भूमावसपत्नं वृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा हृषीकेशं मुठाकेशः परन्तप। न योच्चा इति गोविन्दम् उक्त्वा तुष्टिं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत तेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्मशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूञ्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनो अस्मिन्यथा देहे कौमारय्यौवनञ्जर तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः। आगमापायिनो नित्याः तां चिचिक्षस्व भारत। यं हि न व्यतयन्त्येते पुरुषं पुरुषशभ समदुःखसुखं धीरम् स्वामृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः। उभयोरपि दुष्टोऽन्तः वनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहाः नित्यसोक्ता शरीरिणः। अनाशिनो अप्रमेयस्य तस्माद्युह्यस्व भारत। य एनं वेति हन्तारं निश्चेनं मन्यते हतम्। उभौ तौ न विजानीतः नायं हन्ति न हन्यते। न जायते मियते वा कदाचित् नायं भूत्वा भविता वनभूयः। अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। वेदविनाशिनं नित्यं येनमजमव्ययं कथं स पुरुषः पार्थ
कं घातयति हन्तिकम् मासांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णानन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः अजैनं क्लेदयन् चापः अशोचयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोच एव च नित्यः सर्वगतस्ताणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदित्वेन नानुशोचितुमर्हति अथ चैनं नित्यजातं नित्यव्वा मन्यते मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत व्यक्तानिदनान्येव तत्र का परिदेवना आश्चर्यवत्पश्यति कश्चिदेनम् आश्चर्यवत्पतति तथैव चान्यः आश्चर्यवश्चेन मन्य शृणोति वापेन वेदन चैव कश्चित् देही नित्यमवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि त्वं शोचितुमर्हसि स्वधर्ममपि चावेश विकम्पितुमर्हसि धर्म्यादियुद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमवावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ते तेभ्यया सम्भावितस्य चाकीर्तिः मरणादिरच्यते वयाद्राणदुपरतं मुञ्चन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यासति लाघवम् आवाच्यवादं च बहु वदिष्यन्ति तवाहिताः निन्दन्तस्वसामर्थ्यं ततो दुःखतरं न किम् अतो वा प्राप्यसि स्वर्गं दुःख्वा वा पोषसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे भूत्वा लाभालाभौ च याचयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते अभिहिता साङ्ख्ये बुद्धियोगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य गायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दना वपुशाखायनान्ताश्च बुद्धयो व्ययसायिना यामिमां पुष्टितव्वाचं प्रवदन्त्य विपश्चितः वेदवादारतः वार्ता नान्यदस्तीति वादिनः कामात्मनस्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुला भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां सायपावृतचेतसा व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः त्रैगुण्यो भवार्जुन निद्वन्द्वो नित्यसत्त्वस्थः नित्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतस्तम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुः मा ते सङ्गोस्त्वकर्मणि
योगस्थ कुरु कर्माणि संगं त्यक्त्वा धनञ्जया सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण हवरं कर्म बुद्धियोग धनञ्जया बुद्धो शरणमन्विच सुपणः फलहेतवः बुद्धियुक्तो जहातीह उपेसु प्रदुष्कृते तस्माद् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिव्यतितरिष्यति तदा गन्तासि निर्वीर्यं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितदीः किं प्रभाषेत किमासीत्यं विजेत किम् भगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुदिग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्राणभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायम् ओमोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो हिपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि अरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशेः यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ख्यायतो विषयान् पुंसः सङ्गस्तेषोपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानीन्द्रियैश्वरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां वैरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य अचायुक्तस्य भावना अचाभावयतश्चान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोऽनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाम निमाम्भसीं तस्माद्यस्य महाभावो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानाम् अस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि तानिशा पश्यतो मुनेः आपूर्यमाणामचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे प्रशान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः प्रशान्तिमधिगच्छति एषा भ्रामिस्थिते पार्थ नैनां प्राप्य विमुह्यते स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः हरि ओम्।